श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं द्विचत्वारिंशः सर्गः। मासम् अवधीकृत्य पश्चिमायां दिशिं सीतान्वेषणाय सुग्रीवः सुषेणादीन् प्रहिणोति। अतः प्रस्ताप्य स हरीन् सुग्रीवो दक्षिणां दिशम् अब्रवीन् मेघसङ्काशं सुषेणम् नाम वानरं तारायाः पितरं राजा श्वशुरं भीम विकृतं विक्रमं अब्रवीत् प्राञ्जलिर्वाक्यम् अभिगम्य प्रणम्य च महर्षि पुत्रं मारीचं महर्षि पुत्रं मारीचम् अर्चिष्मन्तं महाकपिं वृतं कपिवरैः शूरैर्महेन्द्रसदृशैः धृतिम् बुद्धिविक्रमसम्पन्नं वैनतेयं समद्युतिं मरीचिर् पुत्रान् मारीचान् नाचिर्माल्यान् महाबलान् ऋषिपुत्रान् शतान् सर्वान् पुत्री चामादिशादृशम् दिशं द्वाभ्यां शतसहस्राभ्यां कपीनां कपिसत्तमाः सुषेण प्रमुखा यूयं वैदेहीं परिमार्गत सौराष्ट्रान् सहबाहलीकान् चन्द्राचित्रांस्तथैव च सपीतान् जनपदान् रम्यान् विपुलानि पुराणि च पुन्नागगहनं कुक्षिं बहुलोद्दालकाकुलं तथा केतककण्ठाश्च मार्गद्वं हरिपुङ्गवाः प्रत्यक्स्त्रोतो बहाश्चैव नद्यशीतजलाशिवाः रामसानमरण्यापि कान्तारगिरयश्च ते तत्र स्थलीर्मरुत्प्राप्या अत्युच्चशिशिराः शिलाः गिरिजालवृतां दुर्गां मार्गित्वा पश्चिमां दिशम् ततः पश्चिममागम्य समुद्रं द्रष्टुमर्हत तिमिनक्राकुलज्जलं गत्वा द्रक्ष्यत वानराः ततः केतककण्डेषु तमालगहनेषु च कपयो विहरिष्यन्ति नारिकेलवनेषु च तत्र सीतां च मार्गद्वं निलयं रावणस्य च वेलातलनिवेष्टेषु पर्वतेषु वनेषु च सुरसी पतनं चैव रम्यं चैव जटापुरम् अवन्ती मङ्गले च तथा चालक्षितं वनं राष्ट्राणि च विशालानि पत्तनानि ततस्ततः सिन्धुसागरैश्चैव संगमे तत्र पर्वतः महान् सोमगिरिनाम शतशृङ्गो महाद्रुमः तत्र प्रस्थेषु रम्येषु सिंहपक्षगमाः स्थिताः तिमिमत्स्य गजांश्चैव नीडान्यारोपयन्ति ते तानि नीडानि सिंहानां गिरिशृङ्गगताश्रये दृप्ताश्च मातङ्गास्तोयदस्वननिस्वनाः विचरन्ति विशालोऽस्मिन् तोयपूर्णे समन्ततः तस्य शृङ्गं दिवस्पर्शं काञ्चनं चित्रपादपम् सर्वमाशु विचेतव्यं कपिभिः कामरूपिभिः
कोटिं तत्र समुद्रस्य काञ्चनीं शतयोजनां ददर्शां दुर्दर्शां पारियात्रस्य गत्वा द्रक्ष्यत वानराः कोट्यस्तत्र चतुर्विंशद् गन्धर्वाणां तपस्विनां वसन्त्याग्नि निकाशानां घोराणां पापकर्मणां पावकार्चिः प्रतीकाशाः समवेता समन्ततः नात्या साधयितव्यास्ते वानरैर्भीमविक्रमैः नादेयं च फलं तस्मात् देशात् किञ्चित् प्लवङ्गमैः दुरासदाहिते वीराः सत्त्ववन्तो महाबलाः फलमूलानि ते तत्र रक्षन्ते भीमविक्रमाः तत्र यत्नश्च कर्तव्यो मार्गितव्या च जानकी नहि तेभ्यो भयं किञ्चित् कपित्वमनुवर्ततां तत्र वैदूर्यवर्णाभा वर्णाभो वज्रसंस्थानसंस्थितः नानाद्रुमलताकीर्णो वज्राणाम महागिरिः श्रीमान् समुदितस्तत्र योजनानां शतं समं गुहास्तत्र विचेतव्याः प्रयत्नेन प्लवङ्गमाः चतुर्भागे समुद्रस्य चक्रवान्नाम पर्वतः तत्र चक्रं सहस्तारं निमित्तं विश्वकर्मणाम् तत्र पञ्चजनं हत्वा हयग्रीवं च दानवम् आजहार ततश्चक्रं शङ्खं च पुरुषोत्तमः तत्र सानुषु रत्ने रम्येषु विशालासु गुहासु च रावणः सह वैदेह्या मार्गितव्यस्ततस्ततः योजनानि चतुष्षष्टिर्विराहो नाम पर्वतः सुवर्णाशृङ्ग सुमहान् मार्गार् अगाधे वरुणालये तत्र प्राज्वयोस्तिषं नाम जातरूपमयं पुरं तस्मिन् वसति दुष्टात्मा नरको नाम दानवः तत्र सानुषु रम्येषु विशालासु गुहासु च रावणः सह वैदेह्या मार्गितव्यस्ततस्ततः तमतिक्रम्य शैलेन्द्रं काञ्चनान्तर दर्शनं पर्वतः सर्वसौवर्णो धारप्रस्रवनायुतः तम्र गजाश्वराहाश्च सिंहाव्याघ्राश्च सर्वतः अभिगर्जन्ति सततं तेन शब्देन दर्पिताः यस्मिन् हरिहय श्रीमान् महेन्द्रः पाकशासनः अभिषिक्त सुरैता राजा मेघो नाम स पर्वतः तमतिक्रम्य शैलेन्द्रं महेन्द्रपरिपालितं षष्टिं गिरिसहस्राणि काञ्चनानि गमिष्यत तरुणादित्यवर्णानि व्राजमानानि सर्वशः जातरूपमयैर् वृक्षैः शोभितानि सुपुष्पितैः तेषां मध्ये स्थितो राजा मरुरुत्तमपर्वतः आदित्येन प्रसन्नेन शैलो दत्तवरः पुरा तेनैव मुक्तशैलेन्द्रः सर्व एव त्वदाश्रयाः मत्प्रसादाद् भविष्यन्ति दिवा रात्रौ च काञ्चनाः त्वयि ये चापि वत्स्यन्ति देवगन्धर्व दानवाः ते भविष्यन्ति भक्ताश्च प्रभया काञ्चनप्रभाः विश्वे देवाश्च वसवो मरुतश्च दिवोकसः
आगत्य पश्चिमा मध्य मेरुमुत्तम पर्वतम आदित्य यमुपतिष्ठन्ति तैश्च सूर्यो विभूजितः अदृश्य सर्वभूतानां हस्तं गच्छति पर्वतं योजनानां सहस्राणि दशतानि दिवाकरः मुहूर्तातेन तं शीघ्रम् अभियाति शिलोच्चयम् शृंगे तस्य महद्दिव्यं भवनं सूर्यसन्निभं प्रासादगणसंभादं विहितं विश्वकर्मणा शोभितं तरुभिश्चत्रैर्नानापक्षितमाकुलैः निकेतं पाशहस्तस्य वरुणस्य महात्मनः अन्तरा मेरुमस्तञ्च तालोदशशिरा महान् जातरूपमयः श्रीमान् व्राजते चित्र वेदिकः तेषु सर्वेषु दुर्गेषु सरत्सु च सरित्सु च रावणसह वैदेह्या मार्गितव्यस्ततस्ततः यत्र तिष्ठति धर्मज्ञस्तपसा स्वेन भावितः मेरुसावर्णिरित्येष ख्यातो वै ब्रह्मणा समः पृष्टव्यो मेरुसावर्णिर् महर्षिः सूर्यसन्निभः प्रणम्य शिरसा भूमौ प्रवृत्तिं मैथिलीं प्रति एतावञ्जीवलोकस्य भास्करो रजनीक्षये कृत्वा वितिमिरं सर्वं हस्तं गच्छति पर्वतम् एतावद्वानरैः शक्यं गन्तुं वानरपुङ्गवाः असाक्यकरममर्यादं न जानीमस्ततः परम् अवगम्यतु वैदेहीं निलयं रावणस्य च हस्तं पर्वतमासाद्य पूर्णे मासे निवर्तत ऊर्ध्वं मासान्नवस्तव्यं वसन्वद्यो भवेन्मम सहैव शूरायुष्माभिः श्वशुरो मे गमिष्यति श्रोतव्यं सर्वमेतस्य भवद्भिदिष्टकारिभिः गुरुरेष महाबाहुः श्वशुरो मे महाबलः भवन्तश्चापि विक्रान्ता प्रमाणं सर्व एव हि प्रमाणमेनं संस्थाप्य पश्यद्वं पश्चिमां दिशं दृष्टायां तु नरेन्द्रस्य एतन् याममित तेजसः कृतकृत्या भविष्यामः कृतस्य प्रतिकर्मणा अतो न्यदति यदपि यत्कार्यम् कार्यस्यास्य प्रियं भवेत् संप्रदार्य भवद्भिश्च देशकालात् संहितं ततः शुषेण प्रमुखाः प्लवङ्गमाः सुग्रीववाक्यं निपुणं निशम्य अमा आमन्त्र्य सर्वे प्लवगाधिपास्ते जग्मुर्दिशं तां वरुणाभिगुप्ताम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे द्विचत्वारिंशः सर्गः।